नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी अदानी संघस्य अदानी एंटरप्राइजेस् इति प्रधानसङ्घेन कृते माननष्टव्यवहारे माध्यमप्रवर्तकं रवि नायर महोदयं विरुद्ध्य गुजरात् उच्चन्यायालयः एकं वर्षं यावत् दण्डं 5,000 रूप्यकाणि दण्डरूपेण च न्यायाधीशेन विहितं कृतमस्ति। अदानी संघस्य प्रतिच्छायां सत्कीर्तिं च नाशयितुम् अपकीर्तिकराः प्रस्तावनाः एक्स्पोस्ट् द्वारा प्रसिद्धीकृताः प्रचलिताश्च इति हेतोः एव एनं निर्णयं न्यायाधीशः अदात्। अपकीर्तिकराः प्रस्तावनाः न्यायपराणि अभिप्रायाः नियमपराः विमर्शनाश्च न सार्वजनीनानां निक्षेपकानाम् अन्तः संघस्य विश्वास्यतां छेत्तुमेव सः उद्युक्तः आसीदिति अदानी संघः न्यायालये वादमुखम् उन्नयति स्म। अदानी संघस्य वादमुखानि समीचीनमिति न्यायाधीशः सन्दृश्य एव ईदृशदण्डनिर्णये उद्युक्तः अस्ति। केरळप्रदेश कांग्रेस् समितेः अध्यक्षस्थाने वरिष्ठनेता भूतपूर्व UDF संयोजकः श्री बन्नी बहनान् महोदयः आगच्छेदिति श्रूयते। वर्तमानकाल अध्यक्षः श्री सन्नी जोसफ विधानसभा निर्वाचने मत्सररङ्गे आगमिष्यति इत्यतः एव तत्स्थानात् महोदयमिमं परिवर्तयितुं चर्चाः नयन्ति। स्वीयमण्डले प्रवर्तनसमयं परिमितं भवतीत्यतः एव अस्य अध्यक्षपदव्यां श्री बन्नी बहनान् महोदयं परिगणयति। राज्यस्य भूरिपक्षनेतृत्वताल्पर्यम् अस्य उपरि एव वर्तते। आण्टो आण्टनी महोदयमपि नेतृत्वस्थाने पूर्वं परिगणितवान्, किन्तु शबरिमला उन्निकृष्णन् पोट्टी विवादपश्चात्तले अस्य नाम्नः परिगणना न लब्धा च। धन्यवादः।